ॐ तच्छय्योरावृणीमहे। गातुम् यज्ञाय गातुम् यज्ञपतये दैवे स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः। ऊर्ध्वम् जिगातु भेषजम्। शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम्। ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामश्वम् पुरुषाणम्। पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति। अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवेजुषताम्। एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि। ताम् सोऽस्मिताम् हिरण्यप्राकारामाद्राम् ज्वलन्ति तृप्ताम् अर्पयन्ति पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम्। त्रिपादोर्ध्व उदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वम् व्यक्रामत्। सा शनानशने अभि चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्ठामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् ऋणे। तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायाम् तरायाश्च बाह्या अलक्ष्मीः। यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः। उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे। सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम्। च्युत्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वानिर्नुद मे गृहात्। त्रैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये। गन्धद्वाराम् दुराधर्षान् नित्यपुष्टाम् करीषिणीम् ईश्वरीगुम् सर्वभूतानाम् तामिहोपह्वये श्रियम्। तस्माद्यज्ञात् सर्वहुतः संभृतम् पृषदाज्यम् पशोगस्तागश्चक्रे वायव्यान आरण्यान् ग्राम्याश्च ये मनसः काममाकोदिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य महिष्ये श्रयताम् यशः। तस्माद्यज्ञात् सर्वहुतः ऋतः सामानि जघ्निरे छन्दागुंसि जघ्निरे तस्मात् यजुस्तस्मादजायत। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनी। तस्मादश्वा अजायन्त एकेतो भयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजापयः। आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले। यत्पुरुषम् यदधुः कतिधा व्यकल्पयन् मुखम् किमस्य को बाहु का भूरूपादावुच्येते। आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत। आर्द्राम् यत्करिणीम् यष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः। चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत। तामावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषानहम्। नाभ्या आसीदन्तरिक्षम् शीर्ष्णोऽद्योः समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्प। ॐ शान्तिः शान्तिः शान्तिः।